ఆ
Amen.
nada más, la hembra fuera. Thank you.
It is believed that Chandramouleshwara Lingam from the Lord Ishwara was given to Adi Shankaracharya at Kashi in an appearance of Lord Vishveshwara. It is an awe-inspiring to see the Sringeri Jagatgurus worshipping this rare lingam with a great care and devotion at Dakshinanmaya Sri Sharada Peetam Sringeri since 1200 years. Whenever Acharya goes on Yatra, the rare Ishwara Lingam is always carried along with him for puja. This unbroken process is helping bestowing welfare to the devotees and all truth seekers. हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रृण्वन्नोतिभिः सेदसादनम् श्रीमहागणपतये नमः। ॐ हिरण्यवर्णाश्युचयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्नीया गर्भं दधिरे विरूपास्तान आपश्यग्स्यो न भवन्तो या साकं राजा वरुणो याति मध्ये सत्या नृते अवपश्यञ्जनानाम् मधश्च्युतश्युजयो याः पावकास्तान आपश्यग्स्यो न भवन्तो यासां देवा दिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं मयसोन्दन्ति शुक्रास्तान आपश्यग्स्यो न भवन्तो शिवेन वाचक्षुषा पश्यतापशिवया तनुवापस्पृशत त्वचं मे सर्वागुम् अग्निगुम् रप्सुषदो हुवे वोमयिवर्चो बलमोजो निधत्त यददः संप्रयतीरहावनदता हते तस्मादा नद्यो नामस्थता वो नामानि सिन्धवः यत्प्रेषिता वरुणेन ता श्रीभगम् समवल्गता तदा प्नोदिन्द्रो वो यतेस्तस्मादापो अनुस्थना अपकामग्रस्यन्दमाना अविवरतवो हि गम् इन्द्रवश्शक्तिभिर्देवेस्तस्माद्वार्णामवोहितम् एको देवो अप्यतिष्ठत्स्यन्दमाना यथा वशम् उदारिषुर्महेरिति तस्मादुदकमुच्यते आपो भद्रा घृतमिदाप आसुरग्निशोमो बिभ्रत्याप इत्ताः तीव्ररसो मधुमृचामरङ्गम आमा प्राणेन सह वर्चसागन् आदिपश्याम्युतवा शृणोम्या माघोषो गच्छति वाङ् आसाम् मन्ये भेजानो अमृतस्य तर्हि हिरण्यवर्णा अद्रपय्यता वः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वशिमतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षया यदिन्वथ आपो जन यथा जनः दिविश्रयस्वान्तरिक्षे यतस्वपृथिव्यासम्भव ब्रह्मवर्चसमसि ब्रह्मवर्चसा यत्त्वा
अपाङ्ग्रहान् गृह्णाति आप्यायस्व समेदुते विश्वतः सोमवृष्णिजम् भवावाजस्य सङ्गते आप्यायस्व मदिन्दमसोम विश्वाभिरोतिभिः भवानः सप्रथस्तमः सन्तेपयागंसि समुयन्तु वाजाः संवृष्ण्यान्यभिमातिशाः आप्यायमानो अमृताय सोमदिविश्रवागस्योत्तमानिधिष्वा सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भव स्वमाम् भवोद्भवाय नमः अधिक्राण्णो अकारि सञ्जिष्णारश्वस्य भाजिनः सुरभिनामुखाकरप्रण आयोगम् शितारिषत् आदधिक्राश्यवसा पञ्चकृष्टे सूर्य इव ज्योतिषापस्ततान सहस्रशाश्यतसा वाज्यर्वा प्रणक्तुमध्वासमिमावचागुंसि वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सवितोत्मुना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घृतम् मिमिक्षिरे घृतमस्य यो निर्घृते श्रितो घृतमुवस्य धाम अनश्वधमावहमादयस्व स्वाहा घृतम् वृषभवक्षि हव्यम् अघोरेभ्यो धघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुदोषसि मधुमत्पार्थिवगुम् रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः यन्मधुनो मधव्यम् परममन्नाद्यम् वीर्यम् तेनाहम् मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोऽन्नादो मधव्योऽसानि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् पानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगम् हिरण्यम् अभ्यः सम्भूतममृतम् प्रजासु तत्सम्भरन्नुत्तरतो निधाय अतिप्रयच्छन्दुरिदिन्तरेयम् स्वादुःपवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अदाभ्यः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः अपैतु मृत्युरमृतम् न आगन्वैव स्वतो नो अभयम् कृणोतु
पर्णम् वनस्पतेरिवाभिनश्येयतागम् रजिः सचतान्नश्य चेपतिः परम् मृत्यो अनुपरे हि पन्थायस्ते स्वितरो देवजानात् चक्षुष्मते शृण्वते ते ब्रवीभिमानः प्रजागम् रीरिषोमोत वीरान् वातम् प्राणम् मनसान्वारभामहे प्रजापतीयो भुवनस्य गोपाः स न मृत्योऽस्त्रायताम् पात्मगम् हसोज्योग्जीवा जरामशीमहि अमत्र भूय दधयद्यमस्य बृहस्पते अभिषस्तेन मुञ्चः प्रत्यौहतामश्विना मृत्युमस्माद्देवानामग्नेऽभिषजाशचीभिः हरिवम् हरन्तमनुयन्ति देवा विश्वस्येषानम् वृषभम् मतीनाम् ब्रह्म स्वरूपमनुमेदमागादयनम् मा विवधीर्विक्रमस्व शल्कैरग्निमिन्धानमुभौ लोकौ सनेमहम् उभयोर्लोकयोरुध्वादिमृत्यन्तराम्यहम् मा छिदो मृत्यो मावधीर्मा मे बलम् विवृहो मा प्रमोषीः प्रजाम् मामेरीरिष आयुरुग्रनुचक्षसन्त्वा हविषा विधेम मानो महान्तमुतमानो अर्भकम् मानमुक्षन्तमुतमान उक्षितम् मानोऽवधीः पितरम् मोत मातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितोऽवधीर्हविष्मन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञस्यामपतयोरयीणाम् स्वस्तिदा विशस्वतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुरयेतु नः स्वस्तिदा अभयङ्करः त्र्यम्बकै यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतार अपमृत्युमपक्षुधम् अपेथः शपथञ्जहि अधानो अग्न आवह रायस्पोषकम् सहस्रिणम् एते सहस्रमयुतम् पाशाः मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा भोर्भुवः स्वः ओजो बलम् ब्रह्मक्षत्रम् यशो महत् सत्यन्तपो नाम रूपममृतम् चक्षुश्रोत्रम् मन आयुः विश्वं यशो महः समन्तपो हरोभाः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि शम् प्रजाभ्यो यजमानाय लोकम् ओर्जम् पुष्टिम् ददद्भ्यावृत्स्व सर्वेषु वा येषु लोकेषु मृत्यवान्वायत्ताः तेभ्यो यदाहुतेर्न जुहुयात् लोके लोकयेनम् मृत्युर्विन्देर् मृत्यवे स्वाहा मृत्यवे स्वाहेत्यभिपूर्वमाहुतिर्जुहोति
लोकाल्लोका देव मृत्युमवयजते नैनल्लोके लोके मृत्युर्विन्दति यदमुष्मै स्वाहामुष्मै स्वाहेति जुह्वत्सञ्चक्षीत बहु मृत्युममित्रम् कुर्वीत मृत्यवे स्वाहेत्येकस्मा एवैकाञ्जुहुयात् ये को वा अमुष्मिल्लोके मृत्युः अशनया मृत्युरेव तमेवामुष्मिल्लोके वयजते भ्रूणहत्यायै स्वाहेत्यवभृथ आहुतिम् जुहोति भ्रूणहत्यामेव वयजते तदाहुः यद्भ्रूणहत्या पात्र्याथा कस्माद्यज्ञे विक्रियत इति अमृत्युर्वा अन्यो भ्रूणहत्याया इत्याहुः भ्रूणहत्या वाव मृत्युरिति यद्भ्रूणहत्यायै स्वाहेत्यवभृत आहुतिम् जुहोति मृत्युमेवाहुत्या तर्पयित्वा परिपाणम् कृत्वा भ्रूणघ्ने भेषजम् करोति एतागुम् हवै मुण्डिभ औदन्यवः भ्रूणहत्यायै प्रायश्चित्तिम् विदाञ्जकार यो हास्यापि प्रजायाम् ब्राह्मणगुम् हन्ति सर्वस्मै तस्मै भेषजम् करोति जुम्बकाय स्वाहेत्यवभृत उत्तमामाहुतिम् जुहोति वरुणो वै जुम्बकः अन्तत एव वरुणमवयजते खलतेर्विक्लिधस्य शुक्लस्य पिङ्गाक्षस्य मूर्धम् जुहोति एतद्वै वरुणस्य रूपम् रूपेणैव वरुणमवयजते गन्धद्वारान्दुराधर्षान्नित्यपुष्टाङ्गरेषिणी ईश्वरेगुम् सर्वभूतानान्तामिहोपह्वये श्रियम् उपास्मै गायता नरः पवमानायेन्दवे अभिदेवाङ्गि यक्षते आयने ते परायणे दूर्वारोहन्तु पुष्पिणी हृदाश्च पुण्डरीकाणि समुद्रस्य गृहा इमे तत्सुवर्णगुम् हिरण्यमभवत् तत्सुवर्णस्य हिरण्यस्य जन्म य एव गुम् सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति तच्छञ्योरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 अस्य रुद्रस्य प्रश्नस्य अघोरऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निक्रतुचरमायाविष्टकायागम् शतरुद्रीये जपाभिषेके विनियोगः सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रानुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ परमेष्ठी ऋषिः श्रीसाम्ब सदाशिवो देवता
శ్రీసాంబ సదాశివ ప్రీత్యర్థే అభిషేచనే వినియోగః అగ్నిహోత్రాత్మనే అంగుష్ఠాభ్యాం నమః దర్శపూర్ణమాసాత్మనే తర్జనీభ్యాం నమః చాతుర్మాస్యాత్మనే మధ్యమాభ్యాం నమః నిరోఢపశుబంధాత్మనే అనామికాభ్యాం నమః జ్యోతిష్మాత్మనే కనిష్ఠికాభ్యాం నమః సర్వక్రత్వాత్మనే కరతలకర పృష్ఠాభ్యాం నమః అగ్నిహోత్రాత్మనే హృదయాయ నమః దర్శపూర్ణమాసాత్మనే శిరసే స్వాహా చాతుర్మాస్యాత్మనే శిఖాయై వషట నిరోఢపశుబంధాత్మనే కవచాయహం జ్యోతిష్మాత్మనే నేత్రత్రయాయ భౌషట సర్వక్రత్వాత్మనే అస్త్రాయ భట భోర్భువః సువరోమితి దిగ్బంధః ధ్యానం ఆపాతాళనభస్తలాంగభువన బ్రహ్మాండమా విస్ఫుర జ్యోతిస్ఫాటికలింగమౌళి విలసత్పూర్ణేందువాంతామృతైః అస్తోకాప్లుతమేకమీశమనిశం రుద్రానువాకాంజపంధ్యాయే దీప్సితసిద్ధయే ధ్రువపదం విప్రోభిషించేచ్ఛివం బ్రహ్మాండం వ్యాప్తదేహాభసితహిమరుచాభాసమానా భుజంగైః కంఠే కాలాః కపర్దాకలితశశికలాశ్చండకోదండహస్తాః త్ర్యక్షారుద్రాక్షభూషాః ప్రణతభయహరాః శాంభవామూర్తిభేదాః రుద్రాశ్రీరుద్రసూక్తప్రకటితవిభవానః ప్రయచ్ఛంతు సౌఖ్యం శంభవే నమః ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే రుద్రమన్యవభూతోదయిషభే నమః నమస్తే అస్తు ధన్వనే బాహుభ్యాముదతే నమః యాతైష శివతమా శివం బభోమతే ధనుః శివాశరవ్యా యాతవతయా నో రుద్రమృడయా యాతే రుద్ర శివా తనోరఘోరా పాపకాశినీ తయా నస్తను వాశంతమయా గిరిశంతాభిచాకశీః యామిషం గిరిశంత హస్తే బిభర్ష్యస్తవే శివాంగిరిత్రతాంగురుమాహిగుంసేః పురుషం జగత్ శివేన వచసా త్వా గిరిశాక్షా వదామసి యథా నః సర్వమిజ్జగత యక్ష్మగం సుమనా అసత్ అధ్యవోజదధి భక్తా ప్రథమో దైవ్యాభిషక్ అహేగశ్చ సర్వాణ్యం భయం సర్వాశ్చ యాతు ధాన్యః అసౌ యస్తామ్రో అరుణ ఉత బభ్రుః సుమంగళః యే చేవాగుం రుద్రా అభితో దిక్షుః శ్రితాః సహస్రశో వైశాఖం హేడయీమహే అసౌ యో వసర్పతి నీలగ్రీవో విలోహితః ఉతైనం గోపా అదృశన్న దృశన్నుదహార్యః ఉతైనం విశ్వా భూతాని సదృష్టో మృడయాతినః నమో అస్తు నీలగ్రీవాయ సహస్రాక్షాయ మీఢుషే అథో యే అస్య సత్వానోహం తేభ్యోకరం నమః ప్రముంచ ధన్వనస్త్వముభయోరాత్రియోర్ద్యాం యాశ్చ తే హస్త ఇషవః పరాత భగవో వప అపతత్య ధనుస్త్వగుం సహస్రాక్షశతే శుధే నిశీర్య శల్యానాం ముఖా శివో నః సుమనాభవ విజ్యం ధనః కపర్దినో విశల్యో బాణవాగుం ఉత అనేషన్నస్యేషవ ఆభురస్య నిషంగతిః యాతే హేతిర్మేఢుష్టమహస్తే బభూవతే ధనుః తయాస్మాన్ విశ్వతస్త్వమయక్ష్మయా పరిద్భుజ నమస్తే అస్త్వాయుధాయ నాతతాయ ధృష్ణవే ఉభాభ్యాముతతే నమో బాహుభ్యాం దవధన్వనే
परिते धन्वनो हेति रस्मान् वृणक्तु विश्वतः अथो य इषुभिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विंव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यैरगताम् पतये नमो नमो रुद्राय तथा विनेक्षेत्राणाम् पतये नमो नमः सोतायाहं जायवनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधि नाम पतये नमो नम उच्चैर्घोषायाक्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानायनिम् व्याधिनाम् व्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे सेनानाम् पतये नमो नमो निषङ्गिण निषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्थायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमस्रकाविभ्यो दिघागम् सद्भ्योमुष्णताम् पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानाम् पतये नमो नम उष्णेशिने गिरिचराय कुलुञ्चानाम् पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्यो स्वपदिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रगंहतेभ्यश्च वो नमो नम गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमस्वभ्यश्वपदिभ्यश्च वो नमः
నమో భవాయ చ రుద్రాయ చ నమః శర్వాయ చ పశుపతయే చ నమో నీలగ్రీవాయ చ శితికంఠాయ చ నమః కపర్దినే చ వ్యప్తకేశాయ చ నమః సహస్రాక్షాయ చ శతధన్వనే చ నమో గిరిశాయ చ శిబిభిష్టాయ చ నమో మేఢుష్టమాయ చ సుమతే చ నమో హ్రస్వాయ చ వామనాయ చ నమో బృహతే చ వర్షీయసే చ నమో వృద్ధాయ చ సంవృద్ధ్వనే చ నమో అగ్ర్యాయ చ ప్రథమాయ చ నమ ఆశవే చాధిరాయ చ నమ శీఘ్రియాయ చ శేభ్యాయ చ నమ ఊర్మ్యాయ చ వస్వన్యాయ చ నమ స్రోతస్యాయ చ ద్వీప్యాయ చ నమో జ్యేష్ఠాయ చ కనిష్ఠాయ చ నమః యజామహే చ పరధన్యవే రుద్రాయ విష్ణవే మృత్యర్మే పాహి సదాశివ అగ్నా విష్ణు సజోషసేమా వర్ధంతు వాంగిరః యుమ్నైర్వాజేభిరాగతం వాజశ్చ మే ప్రసవశ్చ మే ప్రయతిశ్చ మే ప్రసిదిశ్చ మే ధీతిశ్చ మే క్రతుశ్చ మే స్వరశ్చ మే శ్లోకశ్చ మే శ్రావశ్చ మే శ్రుతిశ్చ మే జ్యోతిశ్చ మే శుభశ్చ మే ప్రాణశ్చ మే పానశ్చ మే వ్యానశ్చ మే సుశ్చ మే చిత్తం చ మహాధీతం చ మే వాక్చ మే మనశ్చ మే చక్షుశ్చ మే శ్రోత్రం చ మే దక్షశ్చ మే బలం చ మఓజశ్చ మే సహశ్చ మఆయుశ్చ మే జరా చ మఆత్మా చ మే ధనోశ్చ మే శర్మ చ మే వర్మ చ మేంగాని చ మే స్థాని చ మే పరోగంషి చ మే శరీరాణి చ మే జ్యేష్ఠ్యం చ మహాధిపత్యం చ మే మన్యుశ్చ మే భామశ్చ మే మశ్చ మే భశ్చ మే జయమా చ మే మహిమా చ మే వరిమా చ మే ప్రథిమా చ మే వర్ష్మా చ మే ద్రాఘుయా చ మే వృద్ధం చ మే వృద్ధిశ్చ మే సత్యం చ మే శ్రద్ధా చ మే జగచ్చ మే ధనం చ మే వశశ్చ మే ద్విషిశ్చ మే క్రీడా చ మే మోదశ్చ చ మే జాతం చ మే జనిష్యమాణం చ మే సోక్తం చ మే సుకృతం చ మే విత్తం చ మే వేద్యం చ మే భూతం చ మే భవిష్యత్ చ మే సుఖం చ మే సుపథం చ మరుద్ధం చ మరుద్ధిశ్చ మే క్లుప్తం చ మే క్లుప్తిశ్చ మే మతిశ్చ మే సుమతిశ్చ మే శంచ మే మయశ్చ మే ప్రియం చ మే ను కామశ్చ మే కామశ్చ మే సౌమనసశ్చ మే భద్రం చ మే శ్రేయశ్చ మే వశ్యశ్చ మే యశశ్చ మే భగశ్చ మే ద్రవిణం చ మే యంతా చ మే ధర్తా చ మే క్షేమశ్చ మే ధృతిశ్చ మే విశ్వం చ మే మహశ్చ మే సంవిచ్చ మే జ్ఞాత్రం చ మే సోశ్చ మే ప్రసోశ్చ మే పంచ మే లయశ్చ మరుతం చ మే మృతం చ మే యక్ష్మం చ మే నామయచ్చ మే జీవాతుశ్చ మే దీర్ఘాయుత్వం చ మే న మిత్రం చ మే భయం చ మే సుఖం చ మే శయనం చ మే శోషా చ మే సుదినం చ మే ఓర్చ మే సోనృత చ మే పయశ్చ మే రసశ్చ మే ఘృతం చ మే మధు చ మే సగ్ధిశ్చ మే సపేదిశ్చ మే కృషిశ్చ మే వృష్టిశ్చ మే జైత్రం చ మౌద్భిద్యం చ మే రజశ్చ మే రాజశ్చ మే పుష్టం చ మే పుష్టిశ్చ మే విభుజ మే ప్రభుజ మే బహుజ మే భూయశ్చ మే పూర్ణం చ మే పూర్ణతరం చ మే క్షితిశ్చ మే యవాశ్చ మేన్నం చ మే క్షుచ్చ మే వ్రీహయశ్చ మే యవాశ్చ మే మాషాశ్చ మే దిలాశ్చ మే ముద్గాశ్చ మే ఖల్వాశ్చ మే గోధూమాశ్చ మే మసురాశ్చ మే ప్రియంగవశ్చ మే నవశ్చ మే శ్యామకాశ్చ మే నివారాశ్చ మే
अश्वा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मेऽग्निश्च म आपश्च मे विरुधश्च म औषधयश्च मे गृष्टपत्स्यं च मे गृष्टपत्स्यं च मे ग्राम्याश्च मे पशव आरण्या यज्ञेन कल्पन्ताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च मनेमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुदश्च मदिन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मदिन्द्रश्च मे अन्तरिक्षं च मदिन्द्रश्च मे द्योश्च मदिन्द्रश्च मे दिशश्च मदिन्द्रश्च मे मूर्धा च मदिन्द्रश्च मे प्रजापतिश्च मदिन्द्रश्च मे अगंसश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च म उपागंसश्च मेन्दर्यामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थे च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदग्रहाश्च मे दिग्राह्या ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे महेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीव्रतश्च मे हारियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णिजाश्च मे सृजश्च मे तमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे बोधभृच्च म आधवनीयश्च म आग्नेध्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मेव भृधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सौर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मेदितिश्च मे दितिश्च मे द्यौश्च मे शक्वरे रङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहत् ्रथन्तरे च मे यज्ञेन कल्पेता गर्भाश्च मे वत्साश्च मे त्र्यविश्च मे त्र्यवी च मे दित्यवाच्च मे दित्यौहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्यवाच्च मे दुर्यौहि च मे पष्ठवाच्च मे पष्ठौहि च म उक्षा च मे वशा च म ऋषभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताग्रश्रोत्रैयज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका
च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविगुंशतिश्च मे त्रयोविगुंशतिश्च मे पञ्चविगुंशतिश्च मे सप्तविगुंशतिश्च मे नवविगुंशतिश्च मे एकत्रिगुंशच्च मे त्रयस्त्रिगुंशच्च मे चतस्रश्च मे ष्टौ च मे द्वादश च मे षोडश च मे विगुंशतिश्च मे चतुर्विगुंशतिश्च मे अष्टाविगुंशतिश्च मे द्वात्रिगुंशच्च मे षट्त्रिगुंशच्च मे चत्वारिगुंशच्च मे चतुश्चत्वारिगुंशच्च मे अष्टाचत्वारिगुंशच्च मे वाजश्च प्रसवश्च भिजश्च क्रतुश्च शुभश्च मूर्धा च व्यश्नियश्चाञ्जायनश्चाञ्जश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्थामदानिशगुंसि षद्विश्वे देवाः सोक्तवाचः पृथिवीमातर्मा माहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासगुं शुश्रोषेण्याम् मनुष्येभ्यस्तम् मा देवा अवन्तु शोभाये पितरो न मदन्तो ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुषदेवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषा नः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्व उदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् सशननशने अभि तस्माद् विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इध्वः शरद्धभिः सप्तास्यासन् परिधयः त्रिः सप्त समिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम् तैयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवायजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतम् मृषदाज्यम् पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रजः सामानिजज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यदधुः रतिधा व्यकल्पयन् मुखम् किमस्य कौ बाहु कावोरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ओरो तदस्य यद्वैश्यः पद्भ्यागुंशोद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या
आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्याम् भूमिर्दिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भोधः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णन्तमसः परस्ताद् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवासन्वशे ह्रेश्च ते लक्ष्मेश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्रम् इष्टम् मनिषाणा अमम् मनिषाणा सर्वम् मनिषाणा तच्छय्योरावृणेमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ॐ Thank you.
Yeah.
Thank you.
నమో
Oh,
பிறவாவரம் தரும் பெமானே பிறவாவரம் தரும் பெமானே பிறவாவரம் தரும் பெமானே பிறவாவரம் தரும் பெமானே பிறவாவரம் தரும் பெம்மானே பிறவாவரம் தரும் பெம்மானே பிறவாவரம் தரும் பிறவாவரம் தரும் பிறவாவரம் தரும் இறைவா மறுபடி பிறவாவரம் தரும் மறுபடி பிறவாவரம் தரும் இறைவா மறுபடி பிறவாவரம் தரும் இறைவா மறுபடி பிறவாவரம் தரும் இறந்தாலும் உன் திருவடி மறவாவரம் தரும் பிறவாவரம் தரும் இறந்தாலும் திருவடி மறவாவரம் தரும் பிறவாவரம் தரும் பிறந்தாலும் உன் திருவடி மறவாவரம் தரும் அணிலமேதில் பிறவாவரம் தரும் பெண்மானே பிறவாவரம் தரும் பார்வதி நேயா பக்த சகாயா பார்வதி நேயா Thank you.
ओम नमः शिवाय ओम हरे नमः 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 ओम हरे न
நமனமாகுமா தில்லை சபாபதிக்கு வேறு தெய்வம் சமானமாகுமா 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 தில்லை